ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीदप्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद ॐ श्रीं ह्रीं श्री महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः ॐ श्रीं ह्रीं श्री प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मये नमः